अस्मच्छ्री गुरुचरणारविन्दाभ्यां नमो नमः। श्रीरामचन्द्रपरब्रह्मणे नमो नमः। विश्वेश्वरं साम्बमूर्तिं प्रणिपत्य गिराङ्गुरुं टीकां सुसीतां कुर्वे तत्त्वसङ्ग्रहदीपिकाम्। अद्य अस्माकं चिन्तनविषयः हेत्वाभासः। हेत्वाभासः इत्युक्ते किं भवति इत्युक्ते व्याप्ति अथ च पक्षधर्मता तयोः युक्तः हेतुः एव सद्धेतुः भवति। सद्धेतुः एव साध्यमपि साध्यते। सद्धेतुः केवलान्वयी केवलव्यतिरेकी अन्वयव्यतिरेकी इति त्रिविधः भवति। अन्वयव्यतिरेकहेतौ पञ्चरूपपूर्णः भवति। यदा अस्माभिः पठितमेव पक्षे वर्तते इति कारणात् पक्षसत्वं, सपक्षे अपि वर्तते इति कारणात् सपक्षसत्वं, विपक्षे न वर्तते इति कारणात् विपक्षासत्वम्, अभावितत्वम्, असत्प्रतिपक्षितत्वम् इति पञ्चरूप उपपन्नः भवति। यदि केवलान्वयी तत्र पश्यामः चेत् तत्र विपक्षाभावः वर्तते, अतः तत्र चतुरूपपन्नः एव भवति। तदेव केवलव्यतिरेको सपक्षाभावः वर्तते, अतः तत्रापि चतुरूपपन्नः एव भवति। साध्यमपि साध्यते। असद्धेतुः किम् असद्धेतुः किम्? पर्वतः वन्यमान् धूमात् एक एव हेतुः सद्धेतुः अपि भवितुमर्हति, असद्धेतुः अपि भवितुमर्हति। यदा पर्वतः वन्यमान् धूमात् इत्यत्र यदि पर्वते वन्य साध्यते तत्र तु धूमहेतुः पञ्चरूपपन्नः, तत्तु सद्धेतुः भवति। घटः अभिधेयः प्रमेयत्वात् इति वदामः, तत्र प्रमेयत्वे विपक्षः एव नास्ति इति कारणात् तत्रापि चतुरूपपन्नः एव भवति। यदि एतत् पञ्चरूपेषु यदि एकरूपे वा द्वाभ्यां वा त्रिभिर्वा उपपन्नत्वेन ये हेतुवत् आभासन्ते किन्तु हेतुः न, ते हेत्वाभासाः। आभासन्ते इत्युक्ते प्रतीयन्ते, ते हेत्वाभासाः इति उच्यते। हेत्वाभासः इत्युक्ते हेतुदोषः खलु। दोषविषये किमर्थं पठनीयं? दोषविषये किं पठनीयम् अस्ति, किमर्थं पठनीयम् इत्यपि अस्माकं शङ्का भवेत्। किन्तु यदुच्यते तत्त्वनिर्णये यदा सद्धेतोः सामर्थ्यं भवति तदैव असद्धेतोः अपि सामर्थ्यं वर्तते। यदा दोषः वर्जनीयं भवति, अतः दोषरूपहेतुः किमर्थम् इति यदि वादं भवति लौकिकविषयेषु वादेषु, यदि वादी वदति स्व उपपन्न सम्यक् हेतुः तत्र सद्धेतुः निरूप्य विजयं प्राप्यते, तदैव प्रतिवादिनः असद्धेतुं निरूप्यापि विजयं प्राप्तुं शक्यते। हेतोः आभासाः हेत्वाभासः हेतुदोषाः। यदा व्यभिचारविरोधसत्प्रतिपक्ष असिद्धिबाधाः वर्तन्ते, हेतुवत् आभासन्ते तेपि हेत्वाभासाः भवन्ति। सद्व्यभिचारविरुद्धसत्प्रतिपक्ष असिद्धबाधिताः भवन्ति। हेतोः आभासः हेतुदोषाः इत्युक्ते यदि उदाहरणार्थं पश्यामः, हेतुः इति नास्ति, यदि अहङ्कारः दोषः इति वर्तते, अहङ्कारी इत्युक्ते दोषः तस्मिन् वर्तते इति खलु, तदैव हेतुः दोषः भवति चेत् हेतुदोषः। तादृशदोषयुक्ते हेतुः यत्र वर्तते सः भवति तुष्टहेतुः इति भवति। तदेव वदति सव्यभिचारे विरुद्ध सत्प्रतिपक्ष असिद्धबाधिताः पञ्चहेत्वाभासाः इत्युच्यते। सव्यभिचारः अनैकान्तिकः, सव्यभिचारः अनैकान्तिकः इत्यपि उच्यते। सव्यभिचारः अनैकान्तिकः इति प्राचीनैः उच्यते। सः त्रिविधः भवति: साधारण, असाधारण, अनुपसंहार भेदः। यतः तत् अनेकान्तिकः इति किमर्थम् उच्यते इत्युक्ते तत्र एकः इत्युक्ते साध्यं भवति, एकः इत्युक्ते साध्यं भवति, अन्तः इत्युक्ते नियामकः भवति, व्याप्तेः निरूपकः भवति। एकान्तिकः इत्युक्ते व्याप्तेः निरूपकः, न एकान्तिकः इत्युक्ते अनैकान्तिकः भवति, व्याप्तेः निरूपकः न भवति इति अनैकान्तिकः इति प्राचीनैः उच्यमानः शब्दः अनैकान्तिकः इति। नव्यास्तु सव्यभिचारः व्यभिचारयुक्तः सव्यभिचारः इत्येव स्वीक्रियते।
दीपिकायाम् उक्तम् आसीत् एवं सद्धेतुं निरूप्य असद्धेतुं निरूपयितुं विभजते स व्यभिचारेति अनुमितिप्रतिबन्धक यथार्थ ज्ञानविषयत्वं हेत्वाभासत्वम् इति लक्षणम् उच्यते यत्र अनुमितिः जायमान अनुमितिः प्रतिबध्यते परामर्शः प्रतिबध्यते व्याप्तिज्ञानमपि प्रतिबध्यते तादृशप्रतिबन्धकस्य यथार्थज्ञानविषयत्वमेव तत्र हेत्वाभासत्वम् इति उच्यते अस्माकं तदा यद्विषयकत्वेन ज्ञानस्य अनुमितिः तत्करण अन्यतरप्रतिबन्धकत्वं तत्त्वं दोषसामान्यलक्षणम् इत्यपि अस्माभिः दृष्टमेव आसीत् यत् इत्युक्ते यत्शब्देन तत्र दोषाः स्वीक्रियन्ते यद्विषयकत्वम् इत्युक्ते दोषविषयकत्वं भवति ज्ञानस्य इत्युक्ते दोषविषयकज्ञानस्य अनुमितिः वा परा तत्करण इत्युक्ते परामर्शः वा प्रतिबध्यते तत्त्वं दोषवत्वं भवति तदेव हेत्वाभासत्वं वर्तते अत्र ज्ञानम् इत्युक्ते ज्ञानं कीदृशः ज्ञानं भवेत् अनाहार्य अप्रामाण्य ज्ञान अनास्कन्दित निश्चयात्मकं ग्राह्यं भवति ज्ञानम् इत्युक्ते तादृशं ग्राह्यं भवति अनाहार्य अप्रामाण्य ज्ञानास्कन्दित निश्चयवृत्ति विषयकत्वावच्छिन्न प्रकृत अनुमितिः तत्करण अन्यतर प्रतिबन्धकता एव तत्त्वं तदेव हेत्वाभासत्वम् इति दोषसामान्यलक्षणं भवति तत्र अनाहार्यम् इत्युक्ते किं भवति आहार्यं भवति बाधाकालीन इच्छाजन्यं ज्ञानं घटाभाववत् भूतलं घटवत् इति यदि वदामः तद् आहार्यं भवति आहार्यं यद् न भवति तद् अनाहार्यं भवति तदा तदर्थं किं भवति बाधाकालीन इच्छाजन्यं न भवेत् यदार्थं भवेत् इत्यर्थः भवति वह्न्यभाववत् हृदः वह्निमान् वह्न्यभाववान् इति ज्ञानं तु अप्रमा हृदः वह्निमान् इति कस्यापि तत्र निश्चयः वर्तते चेत् तत् अप्रामाण्यनिश्चय आस्कन्दितं भवति ज्ञानास्कन्दितं भवति पर्वतः वह्निमान् धूमात् धूमे वह्न्यभाववत् वृत्तित्वप्रकारक ब्रह्मज्ञाने व्याप्तिः कदापि न भवति खलु तादृशब्रह्मविषयत्वस्य वर्तमानत्वात् अतिव्याप्तिः भवेत् इत्युक्ते अतः एव तत्र यथार्थज्ञानम् इत्यपि उक्तमासीत् अयं घटः इत्युक्ते घटे ज्ञानविषयत्वं वर्तते उक्तज्ञानविषयत्वं वर्तते खलु तत्रापि हेत्वाभासत्वलक्षणं गच्छति अतिव्याप्तिः भवति खलु इत्युक्ते पर्वतवान् धूमवान् वह्नेः इति व्यभिचारज्ञानं धूमाभाववत् वृत्तिः वह्निः अत्र व्याप्तिरेव प्रतिबन्धकं स्यात् व्यभिचारज्ञानद्वारा व्याप्तिज्ञानप्रतिबन्धक यथार्थज्ञानं तत् भवति सोपाधिकः हेतुः इति व्याप्यत्वासिद्धदोषः अत्र वर्तते मूलं तत्र साध्याभाववद् मूलम् इत्युक्ते तर्कसङ्ग्रहे किमुक्तम् इति तत्र साध्याभाववद् वृत्तिः साधारणः अनैकान्तिकः इत्युक्तम् अनैकान्तिकः त्रिविधः इत्युक्तं खलु एतत् साधारणः अनैकान्तिकः भवति तत्र इत्युक्ते यद्उक्तं खलु यदुक्तं तादृश साधारण त्रिविधम् इत्युक्तं साधारणेषु मध्ये साध्याभाववत् वृत्तिः साधारणः भवति यदा पर्वतः अग्निमान् प्रमेयत्वात् इति प्रमेयत्वस्य वह्न्यभाववति हृदये विद्यमानत्वात् पर्वतः अस्माकं पक्षः भवति वह्नित्वं साध्यं भवति प्रमेयत्वात् इति हेतुना भवति पर्वतः अग्निमान् प्रमेयत्वात् इति प्रमेयत्वहेतुः प्रमेयत्वं सर्वत्र वर्तते ईश्वर ज्ञानविषयकप्रमेयत्वं खलु प्रमाविषयत्वं वर्तते तत्र सर्वत्र वर्तते अतः यत्र यत्र प्रमेयत्वं तत्र तत्र वह्नित्वम् इति व्याप्तिः भवति वा इत्युक्ते तत्र व्याप्तिः न भवति अतः साध्यस्य अभाववद् वृत्तिः वह्नि अभाववृत्तिषु अपि प्रमेयत्वस्य वर्तमानत्वात् सपक्षवृत्तित्वविशिष्टा साध्याभाववद् वृत्तिः वर्तते चेत् तत् साधारणः अनैकान्तिकः साधारणः व्यभिचारः इत्यपि वक्तुं शक्यते यदा तदेव द्वितीयः सर्वसपक्षविपक्षव्यावृत्तः
पक्षमात्रवृत्तिः असाधारणः इत्युक्तं सर्वसपक्ष व्यावृत्तत्वम् इत्युक्ते नित्य निश्चितसाध्यवत् आवृत्तित्वं भवति निश्चितसाध्यवत् वृत्तित्वम् आवृत्तित्वं किं भवति साध्य असमानाधिकरण्यम् इति भवति तदेव हेतु साध्य असमानाधिकरण्यम् अस्ति चेत् साध्य असमानाधिकरण्यरूपव्याप्तिज्ञानं प्रतिबन्धकं भवति तथा यदा शब्दः अनित्यः शब्दत्वात् शब्दत्वं हि सर्वेभ्यः नित्येभ्यः अनित्येभ्यः व्यावृत्तं भवति शब्दमात्रवृत्तिः भवति इत्युक्ते तत्र हेतु साध्यसमानाधिकरणं वर्तते वा इत्युक्ते शब्दत्वं नित्यत्वं वर्तते वा तत्र किम् उच्यते सपक्षव्यावृत्तत्वं निश्चितसाध्यवत् आवृत्तित्वं पक्षे निश्चितसाध्यवृत्तित्वं वर्तते वा इत्युक्ते नास्ति तत् निश्चितसाध्यवद्वृत्तित्वम् आवृत्तित्वं वर्तते अतः साध्यसामानाधिकरण्यं द्वयोर्मध्ये न सम्भवति अतः न सम्भवति इति कारणात् अस्य साध्य असमानाधिकारिण्यरूप व्याप्तिज्ञानं न सम्भवति साध्य असमानाधिकरण्यत्वात् तत्र व्याप्तिः न सम्भवति इति तृतीयः भवति अनुपसंहारे इति अनुपसंहारे इत्युक्ते अन्वय व्यतिरेक दृष्टान्तरहितः अनुपसंहारी यदा सर्वम् अनित्यं प्रमेयत्वात् इति अत्र सर्वस्यापि प्रमेयत्वात् दृष्टान्तः नास्ति अन्वयव्यतिरेकदृष्टान्तरहितः इत्युक्ते अन्वयव्याप्तिः वा व्यतिरेकव्याप्तिः वा न भवति यत्र यत्र प्रमेयत्वं तत्र तत्र अनित्यत्वमपि न भवति यत्र यत्र अनित्याभावः नित्यत्वं तत्र तत्र प्रमेयत्वाभावः इति व्यतिरेकव्याप्तिरेकेण सम्भवति तत्र सर्वं पक्षः अनित्यत्वं सर्वं पक्षे स्वरूपसम्बन्धेन तत्र साध्यः भवति तदा ध्वंसप्रागभाव अन्यत्र प्रतियोगित्वरूपं ध्वंसं वा प्रागभावः वा अन्यत्रम् इत्युक्ते केनापि साध्यते अन्वयव्याप्तिना वा व्यतिरेकव्याप्तिना वा तत्र ईश्वरप्रमाविषयत्वप्रमेयत्वं स्वरूपसम्बन्धेन अत्र हेतुत्वरूपेण भासते अत्र स्वरूपसम्बन्धेन हेतुः प्रमेयत्वहेतोः सपक्षः वर्तते वा विपक्षः वा वर्तते वा इत्युक्ते सपक्षः अपि नास्ति विपक्षः अपि नास्ति प्रमेयत्वहेतोः प्रमेयत्वम् इत्युक्ते ईश्वरप्रमाविषयत्वं खलु तत्र सपक्षः विपक्षः किञ्चिदपि नास्ति तत्र अतः प्रमेयत्वम् अनित्याभाववद्वृत्तिः वा अवृत्तिः वा इति संशयः एव भवति निश्चयः तत्र न भवति अतः व्याप्तिसंशयात् अत्र व्याप्तिज्ञानस्य प्रतिबन्धकं भवति तदेव अनुपसंहारित्वम् इत्युच्यते तदा साध्याभावव्याप्तः हेतुः विरुद्धः इत्युक्ते अत्र साध्याभाव व्याप्तहेतुः च साध्याभावनिरूपित व्यतिरेकव्याप्तिः इति अस्माकं स्वीकरणीयम् अत्र व्यतिरेकव्याप्तिः प्रतिबद्धः यदा शब्दः नित्यः कृतकत्वात् शब्दः वर्तते नित्यः वर्तते कृतकत्वम् इत्युक्ते कार्यत्वं कृतकत्वं नित्यत्व अभावेन अनित्यत्वेन व्याप्तं कार्यत्वं नित्यत्वं नास्ति खलु कार्यत्वे तु जन्यते खलु जन्यते नश्यते अतः तस्य नित्यत्वं नास्ति अतः यस्य साध्याभावसाधकम् एतदेव एतत्पर्यन्तं विरुद्धः यदा शब्दः नित्यः कृतकत्वात् इति यत्र यत्र कृतकत्वं तत्र तत्र नित्यत्वाभावः वर्तते तदा यत्र यत्र नित्यत्वाभावः तत्र तत्र कृतकत्वाभावः इति यदि अन्वयव्यतिरेकरपि नास्ति व्यतिरेकव्याप्तिरपि अत्र स्वीकर्तुं न शक्यते अतः एतद्भवति विरुद्धः इति भवति तदनन्तरं यस्य साध्याभावसाधकं हेत्वन्तरं स प्रतिपक्षः यदा शब्दः नित्यः श्रावणत्वात् शब्दत्ववत् इति पुस्तकेषु वर्तते अत्र छन्दत्ववत् इति उच्यते शब्दत्ववत् शब्दः अनित्यः कार्यत्वात् घटवदिति सप्रतिपक्षः द्वयोर्मध्ये एव भवति एकः वदति शब्दः नित्यः श्रावणत्वात् इति अन्यः वदति नाना शब्दः नित्यः कार्यत्वात् इति तस्य उदाहरणं शब्दत्वम् इति दृष्टान्तम् अस्ति अत्र कार्यत्वात् घटवत् इति
अस्य उदाहरणः अनित्यत्वस्य शाब्दे शब्दः नित्यः श्रावणत्वात् शब्दे नित्यत्वं साध्यते श्रावणत्वहेतुना श्रावणत्वप्रत्यक्षे तत्र सामान्यत्वेन नित्यत्वं वर्तते इति कारणात् तत्र शब्दः नित्यः श्रावणत्वात् इति एकः वदति अन्यः वदति न शब्दः अनित्यः यदा कार्यत्वात् तत्र कार्यं वर्तते जन्यत्वं वर्तते अतः अनित्यः एव नित्यं नास्ति इति वर्तते तत्र किं भवति साध्याभावव्यापकं तत्र यदा साध्याभावसाधकम् अत्र साध्याभावः अनित्यत्वम् अनित्यत्वसाधकहेतुः प्रतिहेतुः वर्तते प्रतिपक्षिणः हेतुः वर्तते कार्यत्वम् अत्र वर्तते तदैव अत्रापि शब्दः श्रावणत्वहेतुः तत्र नित्यः इत्यत्र नित्यः इत्यत्र अनित्यत्व यत्र अनित्यः इत्युक्ते अनित्यत्वाभावः इत्युक्ते नित्यः भवति खलु नित्यः इति साधयितुं पूर्वमुक्तवादिनः तत्र प्रतिहेतु श्रावणत्वं वर्तते अतः अत्र कृतकार्यत्वं कार्यत्वात् इति हेतुः प्रतिहेतुः वर्तते इति कारणात् श्रावणत्वं सत्प्रतिपक्षितं भवति अत्र श्रावणत्वात् इति हेतुना साध्यते इति कारणात् प्रतिहेतुः वर्तते इति कारणात् तत्र श्रावणत्वम् अत्र श्रावणत्वं प्रतिपक्षितः हेतुः इति एवम् उच्यते तत्र असिद्धस्त्रिविधः असिद्धः त्रिविधः भवति अन्यत् असिद्धः इति वर्तते तत् त्रिविधः भवति आश्रयासिद्धः स्वरूपासिद्धः व्याप्यत्वासिद्धः इति च आश्रयासिद्धः नाम गगनारविन्दं सुरभि अरविन्दवत् सरोजारविन्दवत् इति आश्रयासिद्धः असिद्धः त्रिविधः उक्तः प्रथमं तत्र आश्रयासिद्धः द्वितीयं स्वरूपासिद्धः तृतीयं व्याप्यत्वासिद्धः इति प्रथमं निरूपयति आश्रयासिद्धः यदा गगनारविन्दं सुरभि अरविन्दत्वात् सरोजारविन्दवत् इति अत्र गगनारविन्दम् आश्रयः स च नास्त्येव स्वरूप इति उक्तम् अतः अत्र किमुच्यते आश्रयासि गगनारविन्दं सुरभि अरविन्दत्वात् गगनारविन्दं पक्षः सुरभित्वं साध्यते अरविन्दत्वात् इति हेतुना किन्तु गगनारविन्दं जगति नास्ति एव गगने अरविन्दमेव नास्ति अतः पक्षत्वासिद्धिः तत्र पक्षं नास्ति तत्र तदा आश्रयासिद्धः नाम आश्रयस्य असिद्धिः तत्र वर्तते आश्रयासिद्धः यदा गगनारविन्दं सुरभि अरविन्दत्वात् सरोजारविन्दवत् इति दृष्टान्तः वर्तते सुरभित्वं यदि गगनारविन्दमेव नास्ति आश्रयमेव न सिद्ध्यते तत्र गगनारविन्दम् आश्रयः भवति आश्रयः इत्युक्ते अधिकरणं भवति स च नास्त्येव अधिकरणमेव नास्ति इति चेत् कथम् अस्माभिः एवं व्याप्तिः दर्शयितुं शक्यते सुरभिः च अरविन्दत्वात् इति अतः एतदपि तत्र दोषः वर्तते आश्रयासिद्धः नाम दोषः आश्रय असिद्धः तत्र भवति द्वितीयः भवति स्वरूपासिद्धः स्वरूपासिद्धः यदा शब्दः नित्यः चाक्षुषत्वात् रूपवत् शब्दः इति पक्षे भवति नित्यः इति साधने नित्यत्वं साध्यः भवति चाक्षुषत्वात् इति हेतुः रूपवत् इति तत्र दृष्टान्तः वर्तते अत्र चाक्षुषत्वं पक्षे नास्ति शब्दस्य श्रावणत्वात् पक्षे शब्दे शब्दः पक्षे वर्तते शब्दे पक्षे चाक्षुषत्वं वर्तते वा इति चेत् पक्षे हेतोः अभावः एव वर्तते पक्षे अतः स्वरूपासिद्धः पक्षे हेतोः अभावः एव स्वरूपासिद्धः इत्युक्ते शब्दे श्रावणत्वमेव वर्तते चाक्षुषत्वं नास्ति इति कारणात् पक्षे हेतोः अभावात् एतत् स्वरूपासिद्धः इत्युच्यते अन्यत् श्वः पश्यामः सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्।